श्रीवामनावतार स्तोत्रम् अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्यशीलिने मङ्गलात्मने यस्तावताररूपाणि ह्यर्जयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं माजिनं तममाजिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्त्यक्तसङ्गानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम् यत्पादाब्जलक्लिन्नसेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम् यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितम् नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिळोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशजं त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी तथैव ऊरुतो वैश्यः पद्भ्यां शूद्र अजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुडः मुखादिन्द्रस्तथाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीश